आत्मीयसुहृदः सर्वेभ्यः नमांसि। अद्य नीतिशतकस्य षष्ठं पद्यम् अनुसन्दधामः। व्यालं बालमृणालतन्तुभिरसौ रोद्धुं समुज्जृम्भते, छेत्तुं वज्रमणिं शिरीषकुसुमप्रान्तेन सन्नह्यते। माधुर्यं मधुबिन्दुना रचयितुं क्षाराम्बुधेरीहते, मूर्खान्यः प्रतिनेतुमिच्छति बलात् सूक्तैः सुदास्यन्दिभिः। अत्र पदच्छेदः एवमस्ति। व्यालं बालमृणालतन्तुभिः असौ रोद्धुं समुज्जृम्भते, छेत्तुं वज्रमणिं शिरीषकुसुमप्रान्तेन सन्नह्यते। माधुर्यं मधुबिन्दुना रचयितुं क्षाराम्बुधेः ईहते, मूर्खान् यः प्रतिनेतुम् इच्छति बलात् सूक्तैः सुधास्यन्दिभिः। अत्र अन्तिमपादः प्रथमं ग्राह्यः। मूर्खान् यः प्रतिनेतुमिच्छति बलात् सूक्तैः सुधास्यन्दिभिः। यः मूर्खान् सूक्तैः सुधास्यन्दिभिः सूक्तैः बलात् प्रतिनेतुमिच्छति इति तस्य अन्वयः। अनन्तरम् एतस्य पादस्य अन्वयः अन्यत्रापि भवति, अन्यपादेषु अपि भवति। यतः यः इति अस्ति तत्र प्रथमपादे असौ इति अस्ति, तत्र अन्वयः अनन्तरं करणीयः। इदानीं मूर्खाणां विषये पुनः वदति भर्तृहरिः। यः मूर्खान् प्रतिनेतुम् इच्छति, प्रतिनेतुं नाम उपदेष्टुम् अथवा उत्तममार्गे नेतुं। प्रति इति अत्र उपसर्गः अस्ति, नीनय धातुः, तुमुन् प्रत्ययः। मूर्खान् इति मूर्खशब्दस्य द्वितीया बहुवचनं। यः मूर्खान् प्रतिनेतुम् इच्छति, कथं प्रतिनेतुं, कथम् उपदेष्टुम् इच्छति? सूक्तैः, सूक्तैः प्रतिनेतुम् इच्छति। सुष्ठु उक्तं सूक्तं। वेदानां मन्त्राः तथा स्तोत्राणि इत्यादीनि सूक्तानि इति उच्यन्ते। तथैव सुभाषितमपि सूक्तमेव, यतः तदपि सुष्ठु उक्तम्। अत्र वच धातोः क्त प्रत्ययः अस्ति। कीदृशैः सूक्तैः? सुधास्यन्दिभिः सूक्तैः। सुधां स्यन्दन्ते इति सुधास्यन्दिनः। सुधा नाम अमृतं, पीयूषम् अमृतं सुधा इति अमरकोशे अस्ति। सुधा नाम अमृतं ददति, स्यन्दनं भवति अमृतस्य। कुतः? सूक्तेभ्यः। तादृशसूक्तानि ये अथवा यानि सूक्तानि सुधां स्यन्दन्ते, अमृतं निस्सरन्ति, निस्सारयन्ति, तादृशैः सूक्तैः कथं प्रतिनेतुमिच्छति?
बलात् बलपूर्वकं हठात् प्रतिनेतुम् इच्छति। यः कोऽपि प्रयत्नं करोति तस्य प्रयत्नः कथं भवति? सफलं भवेत् वा? सफलः प्रयत्नः वा तस्य, अथवा निष्फलः भवेत् वा इति वयं ज्ञातुं शक्नुमः यदि प्रथमपादत्रयं पठामः। तस्य प्रयत्नः कथं? यः एवं करोति, प्रथमपादं गच्छामः। व्यालं बालमृणालतन्तुभिरसौ रोद्धुं समुज्जृम्भते। यः मूर्खान् उपदेष्टुम् इच्छति सः असौ, नाम सः, एषः। किं करोति एषः? व्यालं रोद्धुं समुज्जृम्भते। असौ व्यालं रोद्धुं समुज्जृम्भते। व्यालः नाम सर्पः अथवा दुष्टगजः। चक्रीव्यालसरीसृपः इति अमरकोशे अस्ति। व्यालं दुष्टगजे सर्पे इति विश्वकोशे अस्ति। अत्र दुष्टगजः इत्येव स्वीकरणं वरम्। दुष्टगजं, मदोन्मत्तं गजं नियन्त्रयितुं हस्तिपकः अंकुशस्य प्रयोगं करोति, अथवा सः शृङ्खलया तं बध्नाति। तेन तस्य रोधनं भवति। रुध धातुः तुमुन् प्रत्ययः अत्र रोद्धुं। परन्तु तादृशं मत्तगजं शृङ्खलया वा अंकुशेन वा रोद्धुं शक्यते। परन्तु अत्र एषः मनुष्यः किं करोति? बालमृणालतन्तुभिः, मृणालं नाम कमलस्य नालः, तेन एषः गजं रोद्धुं प्रयतते। कमलनालं तु बहु बिसतन्तुः इत्यपि उच्यन्ते। मृदुलानि भवन्ति, बिसतन्तवः मृदुलाः भवन्ति। तन्तुः इति पुल्लिङ्गशब्दः। तत्र सूत्राणि नरितन्तवः, सूत्रम् इत्यर्थः। तत्र नाम मृणालानां सूत्राणि, मृणालसूत्राणि, मृणालरूपीणि सूत्राणि, मृणालरूपीणि सूत्राणि। तैः सः, तत्रापि बालमृणालतन्तुभिः इति उक्तम्। यदि बाल इति स्वीकृतम्, इतोपि मृदुत्वम् अत्र कथितम्। तादृशैः मृणालतन्तुभिः मत्तगजं रोद्धुं न शक्यते। परन्तु एषः यः मूर्खान् प्रतिनेतुम् इच्छति सः तु तादृशकार्यं करोति। नाम एतत् मृणालतन्तुभिः गजस्य रोधनं यथा व्यर्थम् अथवा न शक्यते, तथैव मूर्खानां प्रतिनयनमपि अशक्यम् इति कथयितुं प्रयतते राजा भर्तृहरिः। अतः पुनः एतस्य पादस्य अन्वयः असौ बालमृणालतन्तुभिः व्यालं रोद्धुं समुज्जृम्भते, उद्यतः भवति। द्वितीयपादं पश्यामः। छेत्तुं वज्रमणिं शिरीषकुसुमप्रान्तेन सन्नह्यते। छेत्तुं, छिदिति धातुः तुमुन् प्रत्ययः अस्ति। किं छेत्तुं?
वज्रमणिं, वज्रः एव मणिः, वज्रः मणिः। वज्रः कठोरतायाः निदर्शनं भवति। वज्रादपि कठोराणि इति उत्तररामचरिते अस्माभिः पठितं। लोकोत्तराणां चेतांसि, लोकोत्तरजनानां चेतांसि वज्रादपि कठोराणि भवन्ति, नाम कठिनतायाः निदर्शनरूपेण वज्रः अत्र स्वीकृतः। अयसः छेदनार्थमपि वज्रस्य उपयोगः भवति। तादृशं वज्रं छेत्तुं सन्नह्यते, उद्यतः भवति, प्रयत्नं करोति। कथं, केन छेदनं? शिरीषकुसुमप्रान्तेन। कुसुमं, कुसुमं नाम स्त्रियः सुमनसः पुष्पं प्रसूनं कुसुमं सुमं, पुष्पमित्यर्थः। पुष्पं तु सुकोमलं भवति। शिरीष नाम पुष्पम्, अत्र शिरीष नाम कुसुमं, तस्य प्रान्तः, प्रकृष्टः अन्तः। तेन वज्रमणेः छेदनं कर्तुं प्रयतते। तदपि अशक्यमेव, मूर्खत्वमेव। अतः यः असौ इति अत्रापि अध्याहारः करणीयः। असौ शिरीषकुसुमप्रान्तेन वज्रमणिं छेत्तुं सन्नह्यते। अस्तु, तृतीयपङ्क्तिं गच्छामः। माधुर्यं मधुबिन्दुना रचयितुं क्षाराम्बुधेरीहते। असौ किं करोति? क्षाराम्बुधेः माधुर्यं मधुबिन्दुना रचयितुम् ईहते। अत्र मधुबिन्दुना, मधुनः बिन्दुः मधुबिन्दुः, मधुक्षौद्रं मक्षिकादि मधुच्छिष्टं तु सिक्थकम् इति अमरकोशे अस्ति। मधुमध्ये पुष्परसे इत्यपि कोशे अस्ति। अत्र सुरा इति न स्वीकरणीयं। मधु नाम अत्र पुष्परसः अथवा किमपि मधुररसः इति स्वीकरणीयः शब्दः। मधुनः बिन्दुः, कणः, तेन किं करोति, किं कर्तुम् ईहते, इच्छति? क्षाराम्बुधेः, क्षारश्चासौ अम्बुधिश्च, अम्बुधिः नाम समुद्रः, अम्बूनि धीयन्ते अस्मिन् इति अम्बुधिः, समुद्रः। समुद्रे अपारं जलं भवति। कथं भवति जलं? क्षारं जलं, तस्य रुचिः लवणः। तत्र जलस्य प्रमाणं तु बहु भवति इति कारणतः केनापि तस्य जलस्य क्षारत्वं निवारयितुम् अशक्यमेव। जगतः कस्मिन्नपि कोणे समुद्रः भवतु, तस्य जलं लवणरुचियुक्तमेव। केनापि तस्य परिवर्तनं कर्तुं न शक्यते। तदपि कथं?
मधुबिन्दुना एकेन मधुकणेन माधुर्यं रचयितुं समुद्रजलस्य माधुर्यम् आनेतुं कर्तुं मधुरस्य भावः माधुर्यं तु अशक्यमेव, मूर्खकार्यं भवति। अतः यः मूर्खान् प्रतिनेतुम् इच्छति तस्य प्रयत्नः एवं भवति। पुनः एकवारम् अन्वयं पश्यामः। यः मूर्खान् सुधास्यन्दिभिः सूक्तैः बलात् प्रतिनेतुम् इच्छति असौ बालमृणालतन्तुभिः व्यालं रोद्धुं समुज्जृम्भते। असौ शिरीषकुसुमप्रान्तेन वज्रमणिं छेत्तुं सन्नह्यते। असौ मधुबिन्दुना क्षाराम्बुधेः माधुर्यं रचयितुम् ईहते। एवं व्यर्थं प्रयत्नं करोति इत्यर्थः। अत्र मालानिदर्शनालङ्कारः अस्ति। शार्दूलविक्रीडितवृत्ते निबद्धं पद्यमस्ति। वयं डॉक्टर विद्वान् कृ गणपतिभट्टमहोदयस्य मधुरस्वरेण एतं पद्यं शृणुमः। सर्वेभ्यः धन्यवादाः। अस्माकम् अनुसन्धानम् एवमेव अनुवर्त्यताम् इति निवेद्य विरमामि।